ॐ नमो भगवते वासुदेवाय। नारद उवाच सैनिका भजनाम्नो ये बर्हिष्मन्दिष्टकारिणः प्रज्वारकालकन्याभ्यां विचेरुरवनीमिमाम् त एकदा तु रभसा पुरञ्जनपुरीन्द्रिपा रुरुधुर्भौमभोगाढ्याजरत्पन्नगपालिता कालकन्यापि बुभुजे पुरञ्जनपुरं बलात् ययाभिभूतः पुरुषः सद्यो निस्सारतां यात् तयोपभुज्यमानां वै यवनाः सर्वतो दिशं द्वार्भिः प्रविश्य सुभृशं प्रार्दयन् सकलां पुरीं तस्यां प्रपेड्यमानायामभिमानी पुरञ्जनः अवापोरुविधां स्तापान् कुटुम्बे ममताकुलः कन्योपगूढो नष्टश्रीः कृपणो विषयात्मकः नष्टप्रज्ञो हृतैश्वर्यो गन्धर्वजवनैर्बलात् विशीर्णां स्वपुरीं वीक्ष्य प्रतिकूलाननादृतान् पुत्रान् पौत्रानुगामात्याञ्जायाञ्च गतसौहृदाम् आत्मानं कन्ययाग्रस्तं पञ्चालानरिदूषितान् दुरन्तचिन्तामापन्नो न लेभे तत्प्रतिक्रियाम् कामानभिलषन्दीनो यातयामांश्च कन्यया विगतात्मगतिस्नेहः पुत्रदारांश्च लालयन् गन्धर्वयवनाक्रान्तां कालकन्योपमर्दिताम् हातुं प्रचक्रमे राजा तां पुरीमनिकामतः भयनाम्नोऽग्रजो भ्राता प्रज्वारः प्रत्युपस्थितः ददाहतां पुरीं कृत्स्नां भ्रातुः प्रियचिकीर्षया तस्यां सन्दह्यमानायां सपौरः सपरिच्छदः कौटुम्बिकः कुटुम्बिन्या उपातप्यतसान्वयः यवनोपरुद्धायतनोग्रस्तायां कालकन्ययां पुर्यां प्रज्वारसंसृष्टः पुरपालोऽन्वतप्यत न शेके सोऽवितुं तत्र पुरुकृच्छ्रोरुवेपथुः गन्तुमैच्छत्ततो वृक्षकोटरादिवसानलात् शिथिलावयवो जर्हि गन्धर्वैर्हृतपौरुषः यवनैररिभीराजन्नुपरुद्धोरुरोदः दुहितृः पुत्रपौत्रांश्च जामिजामातृपार्षदान् स्वत्वावशिष्टं यत्किञ्चिद्गृहकोशपरिच्छदम् अहं ममेति स्वीकृत्य गृहेषु कुमतिर्गृही दध्यौ प्रमदयादीनो विप्रयोग उपस्थिते लोकान्तरङ्गतवति मय्यनाथा कुटुम्बिनी वर्तिष्यते कथं त्वेषा बालकाननुशोचति न मय्यनाशिते भुङ्क्ते नास्नाते स्नाति मत्परा मयि रुष्टे सुसन्त्रस्ता भर्त्सिते यतवाग्भयात् प्रबोधयति मा विज्ञं युषिते शोककर्षिता वर्त्मैतद्गृहमेधेयं वीरसूरपि नेष्यति कथं नु दारकादीनादारकीर्वापरायणाः वर्तिष्यन्ते मयि गते भिन्ननाव इवोदधौ एवं कृपणया बुद्ध्या शोचन्तमतदर्हणं ग्रहीतुं कृतधीरेनं भजनामाभ्यपद्यत पशुवद्यवनैरेष नीयमानस्वकं क्षयम् अन्वद्रवन्ननुपथाः शोचन्तो भृशमातुराः पुरीं विहायोपगत उपरुद्धो भुजङ्गमः यदा तमेवानुपुरे विशीर्णा प्रकृतिं गता विकृष्यमाणप्रसभं यवनेन बलीयसा नाविन्दत्तमसाविष्टः सखायं सुहृदं पुरः तञ्यज्ञपशवोनेन संज्ञप्ता ये दयालुना कुठारैश्चिच्छिदुः क्रुद्धा स्मरन्तोमीवमस्य तत् अनन्तपारे तमसि मग्नो नष्टस्मृतिः समाः शाश्वतेरनुभूयार्तिं प्रमदासङ्गदूषितः
तामेव मनसा गृह्णन् बभूव प्रमदोत्तमा। अनन्तरं विदर्भस्य राजसिंहस्य वेश्मनि उपजेमे वीर्यपणां वैदर्भीं मलयध्वजः। युधि निर्जित्य राजन्यान् पाण्ड्यः परपुरञ्जयः। तस्यां स जनयाञ्चक्र आत्मजामसिते क्षणाम्। यवीयसः सप्तसुतान् सप्तद्रविडभोभृतः। एकैकस्याभवत्तेषां राजन्नर्बुदमर्बुदम्। भोक्ष्यते यद्वंशधरैर्महीमन्वन्तरं परम्। अगस्त्यः प्राग्दुहितरमुपजेमे धृतव्रताम्। यस्यान् दृढच्युतो जात इद्मवाहात्मजो मुनिः। विभज्यतनयेभ्यः क्ष्मां राजर्षिर्मलयध्वजः। आरिराधयिषुः कृष्णं स जगामकुलाचलम्। हित्वा गृहान् सुतान् भोगान् वैदर्भीपदिरेक्षणा। अन्वधावत पाण्ड्येशं ज्योत्स्नेव रजनीकरम्। तत्र चन्द्रवसा नाम ताम्रपर्णीवटोदका। तत्पुण्यसलिलैर्नित्यमुभयत्रात्मनो मृजन्। कन्दाष्टिभिर्मूलफलैः पुष्पपर्णैस्तृणोदकैः। वर्तमानः शनैर्गात्रकर्शनन्तप आस्थितः। शीतोष्णवातवर्षाणि क्षुत्पिपासे प्रियाप्रिये। सुखदुःखे जिति द्वन्द्वान्यजयत्समदर्शनः। तपसा विद्यया पक्वकषायो नियमैर्यमैः। युयुजे ब्रह्मण्यात्मानं विजिताक्षानिलाशयः। आस्ते स्थाणुरिवैकत्र दिव्यं वर्षशतं स्थिरः। वासुदेवे भगवति नान्यद्वेदोद्वहन् रतिम्। सव्यापकतयात्मानं व्यतिरिक्ततयात्मनि। विद्वान् स्वप्न इवामर्षसाक्षिणं विररामः। साक्षाद्भगवतोक्तेन गुरुणा हरिणा नृप। विशुद्धज्ञानदीपेन स्फुरता विश्वतोमुखम्। परे ब्रह्मणि चात्मानं परं ब्रह्म तथात्मनि। वीक्षमाणो विहायेक्षामस्मादुपररामः। पतिं परमधर्मज्ञं वैदर्भीमलयध्वजम्। प्रेम्णा पर्यचरद्धित्वा भोगान् सा पतिदेवता। चीरवासा व्रतक्षामा वेणीभूतशिरोरुहा। बभावुपपतिं शान्ता शिखा शान्तमिवानलम्। अजानती प्रियतमं यदोपरतमङ्गना। सुस्थिरासनमासाद्य यथा पूर्वमुपाचरत्। यदा नोपलभेताङ्घ्रावूष्माणं पत्युरर्चति। आसीत् संविघ्नहृदया यूथभ्रष्टा मृगी यथा। आत्मानं शोचति दीनमबन्धुं विक्लवाश्रुभिः। स्तनावासित्य विपिने सम्प्ररोदसा। उत्तिष्ठोत्तिष्ठ राजर्षे इमामुदधिमेखलाम्। दस्युभ्यः क्षत्रबन्धुभ्यो बिभ्यतीं पातुमर्हसि। एवं विलपति बाला विपिनेऽनुगतापतिम्। पतिता पादयोर्भर्तुरुदत्यश्रोण्यवर्तयत्। चितिन्दारुमयीं चित्वा तस्यां पत्युः कलेवरम्। आदीप्य चानुमरणे विलपन्ती मनोदधे। तत्र पूर्वतरः कश्चित् सखा ब्राह्मण आत्मवान्। सान्त्वयन् वल्गुना साम्ना तामाह रुदतीं प्रभो। ब्राह्मण उवाच का त्वं कस्यासि को वायं शयानो यस्य शोचसि। जानासि किं सखायं मां येनाग्रे विचचर्थः। अपि स्मरसि चात्मानमविज्ञातसखं सखे। हित्वा मां पदमन्विच्छन् भौमभोगरतो गतः। हंसावहं च त्वञ्चार्यसखायौ मानसायनौ। अभूतामन्तरावोकः सहस्रपरिवत्सरान्।
सत्वं विहाय मां बन्धो गतो ग्राम्यमतिर्महीं विचरन् पदमद्राक्षीः कयाचिन्निर्मितं स्त्रिया पञ्चारामं नवद्वारमेकपालं त्रिकोष्ठकम् षट्कुलं पञ्चविपणं पञ्चप्रकृतिस्त्रीधवम् पञ्चेन्द्रियार्था आरामाद्वारः प्राणानवप्रभो तेजोवन्नानि कोष्ठानि कुलमिन्द्रियसङ्ग्रहः विपणस्तु क्रियाशक्तिर्भूतप्रकृतिरव्यया शक्त्यधीशः पुमांस्त्वत्र प्रविष्टो नावबुध्यते तस्मिंस्त्वं रामया स्पृष्टो रममाणो श्रुतस्मृतिः तत्सङ्गादीदृशीं प्राप्तो दशां पापीयसीं प्रभो न त्वं विदर्भदुहिता नायं वीरः सुहृत्तव न पतिस्त्वं पुरञ्जन्यारुद्धो नवमुखे यया माया ह्येषा मया सृष्टा यत्पुमां संस्त्रियं सतीं मन्यसे नो भयं यद्वैहंसौ पश्यावयोर्गतिम् अहं भवान्न चान्यस्त्वं त्वमेवाहं विचक्ष्व भोः न नो पश्यन्ति कवयश्छिद्रं जातुमनागपि यथा पुरुष आत्मानमेकमादर्श चक्षुषोः द्विधा भूतमवेक्षेत तथैवान्तरमावयोः एवं समानसोऽहंसेन प्रतिबोधितः स्वस्थस्तद्व्यभिचारेण नष्टामापः पुनः स्मृतिम् बर्हिष्मन्नेतदध्यात्मं पारोक्ष्येण प्रदर्शितम् यत्परोक्षप्रियो देवो भगवान् विश्वभावनः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां चतुर्थस्कन्धे पुरञ्जनोपाख्याने 28 सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द।